धर्मस्य हानिमभितः परिदृश्य शीघ्रम् कामारपुष्कर इति प्रथिते समृद्धे ग्रामे सुविप्रसदने ह्यभिजातदेव श्रीरामकृष्ण भगवन् तव सुप्रभातम्। बाल्ये समाध्यनुभवसितपक्षिपङ्क्तिम् सन्दृश्य मेघपटले समवापि येन ईशैक्यवेदनसुखं शिवरात्रिकाले श्रीरामकृष्ण भगवन् तव सुप्रभातम्। नानाविधानैः सनातनधर्ममार्गान् क्रैस्तादिचित्रनियमान् परदेशधर्मान् आस्थाय चैक्यमनयोरनुभूतवांस्त्वं श्रीरामकृष्ण भगवन् तव सुप्रभातम्। हे कालिकापदसरोरुहकृष्णभृङ्गम् मातुः समस्तजगताम् अपि शारदाया ऐक्यं ह्यदर्शितरसा परमं त्वयैव श्रीरामकृष्ण भगवन् तव सुप्रभातम्। राखालतारकहरींश्च नरेन्द्रनाथम् अन्यान् विशुद्धमनसः शशिभूषणादीन् सर्वज्ञ आत्मवयुनं त्वमिहानुशास्ये श्रीरामकृष्ण भगवन् तव सुप्रभातम्। नित्यं समाधिजसुखं निजबोधरूपम् आस्वादयन्तव पदे शरणागतांश्च आनन्दयन् प्रशमयन्नुपतिष्ठसे त्वं श्रीरामकृष्ण भगवन् तव सुप्रभातम्। स्वीकृत्य पापमखिलं शरणागतैर्यद् आजीवनं बहुकृतं दयया स्वदेहे तज्जातखेदनिबहं सहसे स्मनाथ श्रीरामकृष्ण भगवन् तव सुप्रभातम्। प्रातः प्रणामकरणं तव पादपद्मे संसारदुःखहरणं सुलभं करोति मत्वेति भक्तिभरिताः प्रतिपालयन्ति श्रीरामकृष्ण भगवन् तव सुप्रभातम्। गातुं स्तुतिस्तव जना अमृतायमानाः सम्प्राप्य दर्शनमिदं तव पादयोश्च धन्या नरेश भवितुं मिलिताः समीपं श्रीरामकृष्ण भगवन् तव सुप्रभातम्। सन्दाय दर्शनसुखं शरणागतेभ्यो मोहान्धकारमखिलं त्वमपाकुरुष्व ज्ञानार्कभक्तिजलधे सकलार्तिहन्तः श्रीरामकृष्ण भगवन् तव सुप्रभातम्। आहैतुकीर्तिकरुणा किल ते स्वभावो दुष्टा कठोरहृदया अपि ते भजन्ते त्वामेव सर्वजगतां जननी प्रपात्रे श्रीशारदेश्वरि रमे तव सुप्रभातम्। सुप्तांस्तु भारतजनान् स्ववचः प्रहारैः उद्बोधयन् विवशयन् निजधर्ममार्गे प्रोत्साहयन् परमतां प्रकटीकरोषि वीरेश दत्तमहिमन्
तव सुप्रभातम्। श्रीरामकृष्ण भगवन् तव सुप्रभातम्।